अभिवादये अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या अजस्रं नवमवारम् अर्थसङ्कल्पनापत्रम् उपस्थाप्य रचयेत् कीर्तिमानम्। अर्थसङ्कल्पनासत्रे प्रधानमन्त्रिणः रिफॉर्म एक्सप्रेस इत्येतत् वेगमाप्नुयात्। रविवासरे सत्यपि अद्य उद्घाटितः भवेत् शेयर मार्केट इत्याख्यः आपणः। निवेशकाः बीएसई अथ एनएसई इत्यत्र कर्तुं शक्नुयुः सामान्य आहरणादिकव्यवहारम्। प्रधानमन्त्री नरेन्द्र मोदी अद्य पंजाब राज्यस्य कुर्यात् यात्राम्। आदमपुर विमानपत्तनस्य नाम गुरु रविदास विमानपत्तनं भवेत्। हलवाड़ा विमानपत्तनस्य नूतनं टर्मिनल भवनमपि उद्घाटयेत् असौ। संयुक्तराज्य अमेरिकादेशेन सह संघर्षस्थितौ शिथिलः जातः ईरानदेशः। उक्तवान् यत् संवादार्थं रूपरेखायां संवादः प्रवर्तमानः। अंडर-19 क्रिकेट विश्वचषके अद्य सुपर 6 इत्येतस्यां स्पर्धायां भारतं पाकिस्तानदेशः च कुर्यातां स्पर्धासाम्मुख्यम्। उभयोः दलयोः दृष्टिः उपान्त्यचक्रे स्थानार्जनपरा। सम्प्रति वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी पंजाब राज्यस्य अद्य यात्रां कुर्यात्। तत्र असौ संत गुरु रविदासजी इत्येतस्य 49-अधिक-600तमजयन्त्याः अवसरे जालन्धरे आदमपुरस्थस्य विमानपत्तनस्य नाम परिवर्तयेत्। गुरु रविदासवर्यस्य नाम्ना एव एतत् विमानपत्तनं कीर्तितं भवेत्। सहैव असौ लुधियाना इत्येतस्य हलवाड़ा विमानपत्तने नूतनं टर्मिनल इत्याख्यं भवनमपि समुद्घाटयेत्। रविदास जयन्त्याः अवसरे प्रधानमन्त्री जलन्धरे डेरा सचखण्ड वल्लन इत्यत्र निरञ्जनदासवर्येण सह अपि मेलनं कुर्यात्। एतस्मिन् अवधौ प्रधानमन्त्री निरञ्जनदासवर्येण सह आध्यात्मिकचर्चामपि कुर्यात् अथ उपस्थितान् भक्तवृन्दान् अपि सम्बोधयेत्। अवधानयोग्यं यत् अनतिचिरम् एव उद्घुष्टेषु पद्मपुरस्कारेषु सन्तश्री निरञ्जनदासवर्यस्य नाम पद्मश्रीः इति सम्माननक्रमे सम्मिलितमस्ति। एतदपि ज्ञातव्यं यत् प्रधानमन्त्रिणा मोदिना 19-द्विसहस्रतमे वर्षे रविदासजयन्ती काश्यां सन्तश्री निरञ्जनदासवर्यस्य गरिममय्याम् उपस्थित्याम् आचरितमासीत् इति। वित्तमन्त्रिपदासीना निर्मला सीतारामन्वर्या अद्य लोकसभायाम् आगामि वित्ताब्दस्य अर्थसङ्कल्पनापत्रं प्रस्तुतं कुर्यात्। लोकसभायाम् उपस्थापनानन्तरम् अर्थसङ्कल्पनापत्रस्य प्रतिः राज्यसभायाम् उपस्थापयिष्यते। 19-द्विसहस्रतमे वर्षे वित्तमन्त्रिरूपेण दायित्वसम्भालनानन्तरं निर्मला सीतारामन्वर्यया प्रस्तोष्यमाणं नवक्रमिकम् अर्थसङ्कल्पनापत्रम् एतत् भवेत्। संसदि अर्थसङ्कल्पनापत्रके भाषणे समाप्ते सति विवरणादिकं दूरभाषयन्त्रेषु अध्यन्तरजाले च उपलब्धं भविष्यति। अर्थसङ्कल्पनासत्रस्य अनन्तरं वित्तमन्त्रिपदासीना देशस्य विभिन्नभागेभ्यः आगतैः महाविद्यालयैः 30 संख्याकैः विद्यार्थिभिः सह संवादं समाचरेत्। अवधानयोग्यं यत् इतः पूर्वं वित्तमन्त्रिपदासीना अनेकैः हितधारकैः सह अर्थसङ्कल्पनासत्रात् पूर्वं परामर्शम् उपवेशनं समाचरितवती आसीत् इति। केन्द्रीय गृहसहकारितामन्त्री अमितशाहः ह्यः पश्चिमबङ्गालस्य बैरकपुरे उत्तरीयचतुर्विंशतिपरगनायां कार्यकर्तृसम्मेलने सहभागं कृतवान्। कार्यक्रमं सम्बोधयन् अमितशाहः पश्चिमबङ्गालराज्यस्य प्रशासनं समाक्षिप्तवान्। गृहमन्त्री पश्चिमबङ्गालराज्यस्य मुख्यमन्त्रिपदारूढां ममता बनर्जी इत्येतां तुष्टीकरणराजनीतये आक्षिप्तवान्। असौ अवदत् यत् टीएमसी इति तृणमूल कांग्रेस सन्नीति सर्वकारः स्वस्य मतकोषस्य तृप्त्यर्थं वन्दे मातरम् इत्यस्य विरोधं करोति। तेन पुनः उक्तं यत् अवैधप्रवेशकानां संरक्षणस्य ममता प्रशासनस्य गमनं सम्प्रति सुनिश्चितमस्ति इति। बंगाल के जन जन तक, हर एक मतदाता तक, हर एक नागरिक तक ये संदेश लेकर जाना है कि वोट बैंक की तुष्टीकरण के कारण घुसपैठियों को खुश करने के लिए ममता बनर्जी
और तृणमूल कांग्रेस वंदे मातरम का विरोध कर रही है। अमित शाहः आनंदपुर मोमो संयंत्राणाम् अग्निकाण्डात् मृत्युम् उपगतेभ्यः श्रमिकेभ्यः श्रद्धासुमनांसि अर्पितवान्। असौ उक्तवान् यत् ममता बनर्जी प्रशासनस्य भ्रष्टाचारेण अयम् अग्निकाण्डः वस्तुतः दुरापन्नः इति। मैंने शुरुआत में कहा, आनंदपुर में लगी आग ये कोई हादसा नहीं है। 25 लोगों की जान गई है, 27 लोग लापता है। और ये कांड क्यों हुआ? क्यों हुआ? ये जो मोमो फैक्ट्री के मालिक है उसमें किसका पैसा लगा है? अब तक मोमो फैक्ट्री के मालिक का अरेस्ट क्यों नहीं हुआ है? मैं ममता जी को पूछना चाहता हूं, अगर ये घुसपैठिए होते तो आपका रिएक्शन ऐसा ही होता क्या? महाराष्ट्र राजनीत्यां शनिवासरे ऐतिहासिकः विशिष्टः च अध्यायः अंकितः गतः। महाराष्ट्र राज्यस्य प्रथमवारं काचित् महिला उपमुख्यमन्त्रीरूपेण दायित्वं स्वीकृतवती। महाराष्ट्र राज्ये दिवंगतस्य पूर्वोपमुख्यमन्त्रिणः अजित पवार इत्येतस्य पत्नी सुनेत्रा पवारः लोकभवने महाराष्ट्रस्य उपमुख्यमन्त्रीरूपेण शपथवचनं स्वीकृतवती। राज्यपालेन आचार्य देवव्रतेन तावत् पदस्य गोपनीयतायाः च शपथवचनं कारितम्। एतस्मिन् अवधौ मुख्यमंत्री देवेन्द्र फडणवीसः अथ उपमुख्यमंत्री एकनाथ शिंदेः चापि उपस्थितौ आस्ताम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना अपि एतदवसरे शुभकामनाः सम्प्रेषिताः। हरियाणा राज्यस्य फरीदाबाद स्थले ह्यः प्रभृति ऊनचत्वारिंशत्तमं सूरजकुण्ड अन्ताराष्ट्रियशिल्पमेलकं समारब्धम्। मेलकमिदं जनवरी मासस्य 31तः फेब्रुवरी मासस्य 15 दिनाङ्कपर्यन्तं प्रवर्तिष्यते। ऐषमः सहभागिराष्ट्रत्वेन मिस्रदेशः अस्ति, अपि च उत्तरप्रदेशः मेघालयः च विषयपरकराज्ये स्तः। दक्षिणदिल्लीं निकषा प्रायः 45 प्रहेलेषु विस्तृते सूरजकुंड मेलक प्रांगणे देश विदेशेभ्यः सम्प्राप्ताः 12 शताधिकाः शिल्पिनः कलाकाराः च स्वस्वशिल्पकलाः तत्र प्रदर्शयन्ति। मेलकस्य उद्घाटनम् उपराष्ट्रपतिना सीपी राधाकृष्णन् वर्येण विहितम्। अस्मिन् अवसरे हरियाणा मुख्यमंत्री नायब सिंह सैनी, राज्यमंत्री राजेश नागरः, अन्ये च अनेके सम्मान्याः गणमान्याः च उपस्थिताः सन्। उपराष्ट्रपतिवर्यः तत्र उक्तवान् यत् सूरजकुंड अन्ताराष्ट्रियशिल्पमेलके लोकल फॉर वोकल इत्येतां भावनां सुदृढं प्रस्तौति। असौ उक्तवान् यत् एतस्मिन् वर्षे 50 देशाः मेलके सहभागं कुर्वन्ति। एतद्धि भारतस्य वसुधैव कुटुम्बकम् इत्येतं चिन्तनं प्रदर्शयति इति। More than 32 countries participating this year. This fair is true embodiment of timeless Indian philosophy of Vasudhaiva Kutumbakam. The whole world is one family, bringing together the nations, cultures and the crafts under one shared roof. That is our Mela today. It brings together the hands that create. It brings together that minds that innovative. And it brings together the traditions that define many countries. केन्द्रीयः कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानः छत्तीसगढ़स्य राजधानीं रायपुरं सम्प्राप्तः। कृषकमेलकस्य महत्त्वं सबलम् असौ प्रतिपादयन् उक्तवान् यत् एतानि कृषकमेलकानि प्रशासनस्य कृषकाणां च मिथः संवादरूपेण कार्यं कुर्वन्ति। अतः असौ कृषकमेलके सहभागं कुर्यात्। शिवराज सिंह चौहानः दुर्ग जनपदस्य प्रगतिशील कृषिकार्याणि प्रशंसितवान्। अथ उक्तवान् यत् सः दुर्ग जनपदस्य कृषकैः समं संवादमपि समाचरेत्। केन्द्रीय मंत्री मुख्यमंत्रिणं विष्णुदेवसायम्, उपमुख्यमंत्रिणं कृषिमंत्रिणं च सम्मिलेत्। एतस्मिन् अवसरे नेतारः कृषि ग्रामीण विकास परियोजनानां विषये चर्चयेयुः इति। छत्तीसगढ़ की इस पवित्र धरती पर एक तो मैं किसानों से संवाद के लिए आया हूं। दुर्ग जिले में किसानों के बीच खेतों में जाके वहां बड़ी प्रगतिशील खेती होती है, उनके साथ चर्चा भी करूंगा, किसानों से संवाद करूंगा और बाद में किसान मेले में भी
भाग लेके, क्योंकि किसान मेला एक सरकार और किसानों के बीच संवाद का सेतु है, तो उसमें भी चर्चा करूंगा। छत्तीसगढ़ के सेक्रेटरिएट में, मंत्रालय में माननीय मुख्यमंत्री जी, उप मुख्यमंत्री जी, कृषि मंत्री जी, उनके साथ कृषि और ग्रामीण विकास की योजनाओं की हम लोग समीक्षा करेंगे। विंशति प्रतिविंशति क्रिकेट स्पर्धामालिकायां गतवासरे भारतेन पञ्चमे निर्णायके च द्वन्द्वे न्यूजीलैंड दलं 46 धावनाङ्कैः पराजितम्। एथं भारतेन पञ्चस्पर्धात्मिका एषा हि श्रृङ्खला 4-1 इत्येतैः खेलान्तरालैः जिता इति। अन्तः 19 वयोवर्गीयायां क्रिकेट विश्वचषक स्पर्धामालिकायां सुपर 6 क्रीडायाम् अद्य भारत-पाकिस्ताने परस्परं सम्मुखी भवतः। उपान्त्यचक्रे स्थानं प्राप्तुम् उभयमपि दलम् अद्य यथाशक्ति प्रयतिष्यते इति। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।